ನಮಸ್ಕಾರ ಭಕ್ತರೆ ರಾಜರಾಜೇಶ್ವರಿ ಜಗನ್ಮಾತೆ ಜಗದಂಬೆ ಮುಂತಾದವುಗಳು ದುರ್ಗಾ ತಾಯಿಯ ಹಲವಾರು ಹೆಸರುಗಳು ಈ ವಿಡಿಯೋದಲ್ಲಿ ನಾವು ಶ್ರೀ ರಾಜರಾಜೇಶ್ವರಿ ಸ್ತವ ಅನ್ನುವ ಒಂದು ಶಕ್ತಿಶಾಲಿ ಮಂತ್ರವನ್ನು ಜಪಿಸುತ್ತಿದ್ದೇವೆ ಈ ಮಂತ್ರವನ್ನು ತ್ಯಾಗರಾಜರು ಬರೆದಿರುವುದು ಈ ಮಂತ್ರವನ್ನು ನಂಬಿಕೆಯಿಂದ ದೇವರನ್ನು ನೆನಪಿಸಿಕೊಂಡು ಜಪಿಸಿದರೆ ಅಥವಾ ಕೇಳಿದರೆ ಸುಖ ಪ್ರಾಪ್ತಿಯಾಗುತ್ತದೆ ವಾಕ್ಚಾತುರ್ಯತೆ ಬರುತ್ತದೆ ಸಂಪತ್ತು ಸೌಂದರ್ಯ ಪ್ರಾಪ್ತಿಯಾಗುತ್ತದೆ ಮತ್ತು ಮಕ್ಕಳಿಗೆ ಸದ್ಬುದ್ಧಿ ದೊರೆಯುತ್ತದೆ ಈ ಮಂತ್ರವನ್ನು ಪ್ರತಿದಿನ ಬೆಳಿಗ್ಗೆ ಸ್ನಾನ ಮಾಡಿದ ನಂತರ ಕೇಳಿದರೆ ಜೀವನ ಪೂರ್ತಿ ಸುಖವಾಗಿ ಬದುಕಬಹುದು ಎಂದು ಮಂತ್ರದಲ್ಲಿ ಹೇಳಲಾಗಿದೆ ಈ ಮಂತ್ರದಲ್ಲಿ ಸಂತತ ಸುಖ ಎಂದು ಕೊಟ್ಟಿದ್ದಾರೆ ಇಂದಿನ ಭಗವದ್ಗೀತೆಯ ಜ್ಞಾನ ಹೀಗಿದೆ ಈ ಶ್ಲೋಕದಲ್ಲಿ ಶ್ರೀಕೃಷ್ಣ ದೇವರು ಯಾರು ಪರಂಗತಿ ಅಂದರೆ ಶ್ರೇಷ್ಠ ಸ್ಥಾನವನ್ನು ತಲುಪುತ್ತಾರೆ ಎಂದು ಹೇಳುತ್ತಿದ್ದಾರೆ ಶ್ಲೋಕ ಮತ್ತು ಅದರ ಅರ್ಥ ಹೀಗಿದೆ ಸ್ತ್ರೀಯೋ ವೈಶ್ಯಾಸ್ತಾ ಈ ಶ್ಲೋಕದ ಅರ್ಥ ಹೀಗಿದೆ ಎಲೆ ಅರ್ಜುನನೆ ನನ್ನನ್ನು ಆಶ್ರಯಿಸಿದ ಸ್ತ್ರೀಯರು ವೈಶ್ಯರು ಹಾಗೆ ಶೂದ್ರರು ಮತ್ತು ಪಾಪ ಜನ್ಮದಲ್ಲಿ ಹುಟ್ಟಿದವರೂ ಸಹ ಪರತರವಾದ ಗತಿಯನ್ನು ಹೊಂದುವರು ಎಂದು ಭಕ್ತರೇ ಮಂತ್ರ ಜಪಿಸುವ ಮೊದಲು ನನ್ನದೊಂದು ವಿನಂತಿ ಇದೆ ನೀವು ಚಾನಲಿಗೆ ಹೊಸದಾಗಿ ಬಂದಿದ್ದರೆ ಚಾನೆಲ್ ಅನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ ಹತ್ತಿರದ ಬೆಲ್ ಬಟನ್ ಅನ್ನು ಒತ್ತಿ ಮಂತ್ರ ಕೇಳುವಾಗ ನಮೋ ಮಾತೆ ಎಂದು ಕಮೆಂಟ್ ಮಾಡಿ ಮತ್ತು ವಿಡಿಯೋಗೆ ಲೈಕ್ ಮಾಡಿ ಭಕ್ತರೆ ಕಣ್ಣು ಮುಚ್ಚಿ ಮಂತ್ರವನ್ನು ಪೂರ್ತಿ ನೂರ ಎಂಟು ಬಾರಿ ಕೇಳಿ ಯಾ ಸುಖಂ ತಥಾ सौन्दर्यम् निगमागमार्थकवितां सत्पुत्र सम्पत्सुखाम् या भक्तेषु ददाति सन्तत सुखम् वाणीं च लक्ष्मीम् तथा सौन्दर्यम् निगमागमार्थकविताम् सत्पुत्र सम्पत्सुखाम् या भक्तेषु ददाति सन्ततसुखम् वाणीं च लक्ष्मीम् तथा सौन्दर्यम् निगमागमार्थकवितां सत्पुत्र सम्पत्सुखा या भक्तेषु ददाति सन्तत सुखं वाणीं च लक्ष्मीं तथा सौन्दर्यम् निगमागमार्थकवितां सत्पुत्र सम्पत्सुखां या भक्तेषु ददाति सन्ततसुखं वाणीं च लक्ष्मीं तथा सौन्दर्यम् निगमागमार्थकवितां सत्पुत्र सम्पत्सुखाम् या भक्तेषु ददाति सन्तत सुखम् वाणीं च लक्ष्मीं तथा सौन्दर्यम् निगमागमार्थकवितां सत्पुत्र सम्पत्सुखाम् या भक्तेषु ददाति सन्ततसुखम् वाणीं च लक्ष्मीं तथा सौन्दर्यम् निगमागमार्थकवितां सत्पुत्र सम्पत्सुखां या भक्तेषु ददाति सन्तत सुखं वाणीं च लक्ष्मीं तथा सौन्दर्यम् निगमागमार्थकवितां सत्पुत्र सम्पत्सुखां या भक्तेषु ददाति सन्ततसुखं वाणीं च लक्ष्मीं तथा सौन्दर्यम् निगमागमार्थकवितां सत्पुत्र सम्पत्सुखां या भक्तेषु ददाति सन्तत सुखं वाणीं च लक्ष्मीं तथा सौन्दर्यम् निगमागमार्थकवितां सत्पुत्र सम्पत्सुखां या भक्तेषु ददाति सन्ततसुखं वाणीं च लक्ष्मीं तथा सौन्दर्यम् निगमागमार्थकवितां सत्पुत्र सम्पत्सुखाम् या भक्तेषु ददाति सन्तत सुखम् वाणीं च लक्ष्मीम् तथा सौन्दर्यम् निगमागमार्थकवितां सत्पुत्र सम्पत्सुखाम् या भक्तेषु ददाति सन्तत सुखम् वाणीं च लक्ष्मीम् तथा सौन्दर्यम् निगमागमार्थकविताम् सत्पुत्र सम्पत्सुखाम् या भक्तेषु ददाति सन्तत सुखम् वाणीं च लक्ष्मीम् तथा सौन्दर्यम् निगमागमार्थकविताम् सत्पुत्र सम्पत्सुखाम् या भक्तेषु ददाति सन्ततसुखम् वाणीं च लक्ष्मीम् तथा सौन्दर्यम् निगमागमार्थकवितां सत्पुत्र सम्पत्सुखां या भक्तेषु ददाति सन्तत सुखं वाणीं च लक्ष्मीं तथा सौन्दर्यम् निगमागमार्थकवितां सत्पुत्र या भक्तेषु ददाति संततसुखं वाणीं च लक्ष्मीं तथा सौन्दर्यम् निगमागमार्थकवितां सत्पुत्र सम्पत्सुखा या भक्तेषु ददाति सन्तत सुखम् वाणीं च लक्ष्मीं तथा सौन्दर्यम् निगमागमार्थकवितां सत्पुत्र सम्पत्सुखाम् या भक्तेषु ददाति सन्तत सुखम् वाणीं च लक्ष्मीं तथा सौन्दर्यम् निगमागमार्थकवितां सत्पुत्र सम्पत्सुखाम् या भक्तेषु ददाति सन्तत सुखम् वाणीं च लक्ष्मीं तथा सौन्दर्यम् निगमागमार्थकवितां सत्पुत्र सम्पत्सुखाम् या भक्तेषु ददाति सन्तत सुखम् वाणीं च लक्ष्मीं तथा सौन्दर्यम् निगमागमार्थकवितां सत्पुत्र सम्पत्सुखां या भक्तेषु ददाति सन्तत सुखं वाणीं च लक्ष्मीं तथा सौन्दर्यम् निगमागमार्थकवितां सत्पुत्र सम्पत्सुखां या भक्तेषु ददाति सन्ततसुखं वाणीं च लक्ष्मीं तथा सौन्दर्यम् निगमागमार्थकवितां सत्पुत्र सम्पत्सुखाम् या भक्तेषु ददाति सन्तत सुखम् वाणीं च लक्ष्मीं तथा सौन्दर्यम् निगमागमार्थकवितां सत्पुत्र सम्पत्सुखाम् या भक्तेषु ददाति सन्ततसुखम् वाणीं च लक्ष्मीं तथा सौन्दर्यम् निगमागमार्थकवितां सत्पुत्र सम्पत्सुखाम् या भक्तेषु ददाति सन्तत सुखम् वाणीं च लक्ष्मीं तथा सौन्दर्यम् निगमागमार्थकवितां सत्पुत्र सम्पत्सुखाम् या भक्तेषु ददाति सन्ततसुखम् वाणीं च लक्ष्मीं तथा सौन्दर्यम् निगमागमार्थकवितां सत्पुत्र सम्पत्सुखा या भक्तेषु ददाति सन्तत सुखम् वाणीं च लक्ष्मीं तथा सौन्दर्यम् निगमागमार्थकवितां सत्पुत्र सम्पत्सुखाम् या भक्तेषु ददाति सन्तत सुखम् वाणीं च लक्ष्मीं तथा सौन्दर्यम् निगमागमार्थकवितां सत्पुत्र सम्पत्सुखा या भक्तेषु ददाति सन्तत सुखं वाणीं च लक्ष्मीं तथा सौन्दर्यम् निगमागमार्थकवितां सत्पुत्र सम्पत्सुखां या भक्तेषु ददाति सन्ततसुखम् वाणीं च लक्ष्मीं तथा सौन्दर्यम् निगमागमार्थकवितां सत्पुत्र सम्पत्सुखा या भक्तेषु ददाति सन्तत सुखम् वाणीं च लक्ष्मीं तथा सौन्दर्यम् निगमागमार्थकवितां सत्पुत्र सम्पत्सुखां या भक्तेषु ददाति सन्ततसुखम् वाणीं च लक्ष्मीं तथा सौन्दर्यम् निगमागमार्थकवितां सत्पुत्र सम्पत्सुखां या भक्तेषु ददाति सन्तत सुखं वाणीं च लक्ष्मीं तथा सौन्दर्यम् निगमागमार्थकवितां सत्पुत्र सम्पत्सुखां या भक्तेषु ददाति सन्ततसुखं वाणीं च लक्ष्मीं तथा सौन्दर्यम् निगमागमार्थकवितां सत्पुत्र सम्पत्सुखा या भक्तेषु ददाति सन्तत सुखं वाणीं च लक्ष्मीं तथा सौन्दर्यम् निगमागमार्थकवितां सत्पुत्र सम्पत्सुखां या भक्तेषु ददाति सन्ततसुखं वाणीं च लक्ष्मीं तथा सौन्दर्यम् निगमागमार्थकवितां सत्पुत्र सम्पत्सुखाम् या भक्तेषु ददाति सन्तत सुखम् वाणीं च लक्ष्मीं तथा सौन्दर्यम् निगमागमार्थकवितां सत्पुत्र सम्पत्सुखाम् या भक्तेषु ददाति सन्तत सुखम् वाणीं च लक्ष्मीम् तथा सौन्दर्यम् निगमागमार्थकवितां सत्पुत्र सम्पत्सुखा या भक्तेषु ददाति सन्तत सुखम् वाणीं च लक्ष्मीं तथा सौन्दर्यम् निगमागमार्थकवितां सत्पुत्र सम्पत्सुखाम् या भक्तेषु ददाति सन्ततसुखम् वाणीं च लक्ष्मीं तथा सौन्दर्यम् निगमागमार्थकवितां सत्पुत्र सम्पत्सुखा या भक्तेषु ददाति सन्तत सुखं वाणीं च लक्ष्मीं तथा सौन्दर्यम् निगमागमार्थकवितां सत्पुत्र सम्पत्सुखां या भक्तेषु ददाति सन्ततसुखम् वाणीं च लक्ष्मीं तथा सौन्दर्यम् निगमागमार्थकविताम् सत्पुत्र सम्पत्सुखाम् या भक्तेषु ददाति सन्तत सुखम् वाणीं च लक्ष्मीम् तथा सौन्दर्यम् निगमागमार्थकविताम् सत्पुत्र सम्पत्सुखाम् या भक्तेषु ददाति सन्तत सुखम् वाणीं च लक्ष्मीम् तथा सौन्दर्यम् निगमागमार्थकवितां सत्पुत्र सम्पत्सुखाम् या भक्तेषु ददाति सन्तत सुखम् वाणीं च लक्ष्मीं तथा सौन्दर्यम् निगमागमार्थकवितां सत्पुत्र सम्पत्सुखाम् या भक्तेषु ददाति सन्ततसुखम् वाणीं च लक्ष्मीं तथा सौन्दर्यम् निगमागमार्थकवितां सत्पुत्र सम्पत्सुखा या भक्तेषु ददाति सन्तत सुखं वाणीं च लक्ष्मीं तथा सौन्दर्यम् निगमागमार्थकवितां सत्पुत्र सम्पत्सुखां या भक्तेषु ददाति सन्ततसुखं वाणीं च लक्ष्मीं तथा सौन्दर्यम् निगमागमार्थकवितां सत्पुत्र सम्पत्सुखाम् या भक्तेषु ददाति सन्तत सुखम् वाणीं च लक्ष्मीं तथा सौन्दर्यम् निगमागमार्थकवितां सत्पुत्र सम्पत्सुखाम् या भक्तेषु ददाति सन्ततसुखम् वाणीं च लक्ष्मीं तथा सौन्दर्यम् निगमागमार्थकवितां सत्पुत्र सम्पत्सुखाम् या भक्तेषु ददाति सन्तत सुखम् वाणीं च लक्ष्मीम् तथा सौन्दर्यम् निगमागमार्थकविताम् सत्पुत्र सम्पत्सुखाम् या भक्तेषु ददाति सन्ततसुखम् वाणीं च लक्ष्मीम् तथा सौन्दर्यम् निगमागमार्थकवितां सत्पुत्र सम्पत्सुखा या भक्तेषु ददाति सन्तत सुखम् वाणीं च लक्ष्मीं तथा सौन्दर्यम् निगमागमार्थकवितां सत्पुत्र सम्पत्सुखाम् या भक्तेषु ददाति सन्ततसुखम् वाणीं च लक्ष्मीं तथा सौन्दर्यम् निगमागमार्थकवितां सत्पुत्र सम्पत्सुखा या भक्तेषु ददाति सन्तत सुखम् वाणीं च लक्ष्मीं तथा सौन्दर्यम् निगमागमार्थकवितां सत्पुत्र सम्पत्सुखाम् या भक्तेषु ददाति सन्ततसुखम् वाणीं च लक्ष्मीं तथा सौन्दर्यम् निगमागमार्थकवितां सत्पुत्र सम्पत्सुखाम् या भक्तेषु ददाति सन्तत सुखम् वाणीं च लक्ष्मीम् तथा सौन्दर्यम् निगमागमार्थकविताम् सत्पुत्र सम्पत्सुखाम् या भक्तेषु ददाति सन्ततसुखम् वाणीं च लक्ष्मीम् तथा सौन्दर्यम् निगमागमार्थकवितां सत्पुत्र सम्पत्सुखां या भक्तेषु ददाति सन्तत सुखं वाणीं च लक्ष्मीं तथा सौन्दर्यम् निगमागमार्थकवितां सत्पुत्र सम्पत्सुखां या भक्तेषु ददाति सन्ततसुखं वाणीं च लक्ष्मीं तथा सौन्दर्यम् निगमागमार्थकवितां सत्पुत्र सम्पत्सुखा या भक्तेषु ददाति सन्तत सुखम् वाणीं च लक्ष्मीं तथा सौन्दर्यम् निगमागमार्थकवितां सत्पुत्र सम्पत्सुखाम् या भक्तेषु ददाति सन्तत सुखम् वाणीं च लक्ष्मीं तथा सौन्दर्यम् निगमागमार्थकवितां सत्पुत्र सम्पत्सुखाम् या भक्तेषु ददाति सन्तत सुखम् वाणीं च लक्ष्मीम् तथा सौन्दर्यम् निगमागमार्थकविताम् सत्पुत्र सम्पत्सुखाम् या भक्तेषु ददाति सन्तत सुखम् वाणीं च लक्ष्मीम् तथा सौन्दर्यम् निगमागमार्थकवितां सत्पुत्र सम्पत्सुखां या भक्तेषु ददाति सन्तत सुखं वाणीं च लक्ष्मीं तथा सौन्दर्यम् निगमागमार्थकवितां सत्पुत्र सम्पत्सुखां या भक्तेषु ददाति सन्ततसुखं वाणीं च लक्ष्मीं तथा सौन्दर्यम् निगमागमार्थकवितां सत्पुत्र सम्पत्सुखाम् या भक्तेषु ददाति सन्तत सुखम् वाणीं च लक्ष्मीं तथा सौन्दर्यम् निगमागमार्थकवितां सत्पुत्र सम्पत्सुखाम् या भक्तेषु ददाति सन्ततसुखम् वाणीं च लक्ष्मीं तथा सौन्दर्यम् निगमागमार्थकवितां सत्पुत्र सम्पत्सुखाम् या भक्तेषु ददाति सन्तत सुखम् वाणीं च लक्ष्मीं तथा सौन्दर्यम् निगमागमार्थकवितां सत्पुत्र सम्पत्सुखाम् या भक्तेषु ददाति सन्तत सुखम् वाणीं च लक्ष्मीं तथा सौन्दर्यम् निगमागमार्थकवितां सत्पुत्र सम्पत्सुखा या भक्तेषु ददाति सन्तत सुखम् वाणीं च लक्ष्मीं तथा सौन्दर्यम् निगमागमार्थकवितां सत्पुत्र सम्पत्सुखां या भक्तेषु ददाति सन्तत सुखम् वाणीं च लक्ष्मीं तथा सौन्दर्यम् निगमागमार्थकवितां सत्पुत्र सम्पत्सुखा या भक्तेषु ददाति सन्तत सुखम् वाणीं च लक्ष्मीं तथा सौन्दर्यम् निगमागमार्थकवितां सत्पुत्र सम्पत्सुखां या भक्तेषु ददाति सन्ततसुखम् वाणीं च लक्ष्मीं तथा सौन्दर्यम् निगमागमार्थकवितां सत्पुत्र सम्पत्सुखाम् या भक्तेषु ददाति सन्तत सुखम् वाणीं च लक्ष्मीम् तथा सौन्दर्यम् निगमागमार्थकविताम् सत्पुत्र सम्पत्सुखाम् या भक्तेषु ददाति सन्तत सुखम् वाणीं च लक्ष्मीम् तथा सौन्दर्यम् निगमागमार्थकवितां सत्पुत्र सम्पत्सुखा या भक्तेषु ददाति सन्तत सुखम् वाणीं च लक्ष्मीं तथा सौन्दर्यम् निगमागमार्थकवितां सत्पुत्र सम्पत्सुखाम् या भक्तेषु ददाति सन्ततसुखम् वाणीं च लक्ष्मीं तथा सौन्दर्यम् निगमागमार्थकवितां सत्पुत्र सम्पत्सुखा या भक्तेषु ददाति सन्तत सुखं वाणीं च लक्ष्मीं तथा सौन्दर्यम् निगमागमार्थकवितां सत्पुत्र सम्पत्सुखां या भक्तेषु ददाति सन्ततसुखं वाणीं च लक्ष्मीं तथा सौन्दर्यम् निगमागमार्थकवितां सत्पुत्र सम्पत्सुखा या भक्तेषु ददाति सन्तत सुखम् वाणीं च लक्ष्मीं तथा सौन्दर्यम् निगमागमार्थकवितां सत्पुत्र सम्पत्सुखां या भक्तेषु ददाति सन्ततसुखम् वाणीं च लक्ष्मीं तथा सौन्दर्यम् निगमागमार्थकवितां सत्पुत्र सम्पत्सुखा या भक्तेषु ददाति सन्तत सुखम् वाणीं च लक्ष्मीं तथा सौन्दर्यम् निगमागमार्थकवितां सत्पुत्र सम्पत्सुखाम् या भक्तेषु ददाति सन्ततसुखम् वाणीं च लक्ष्मीं तथा सौन्दर्यम् निगमागमार्थकवितां सत्पुत्र सम्पत्सुखा या भक्तेषु ददाति सन्तत सुखं वाणीं च लक्ष्मीं तथा सौन्दर्यम् निगमागमार्थकवितां सत्पुत्र सम्पत्सुखां या भक्तेषु ददाति सन्ततसुखं वाणीं च लक्ष्मीं तथा सौन्दर्यम् निगमागमार्थकवितां सत्पुत्र सम्पत्सुखाम् या भक्तेषु ददाति सन्तत सुखम् वाणीं च लक्ष्मीं तथा सौन्दर्यम् निगमागमार्थकवितां सत्पुत्र सम्पत्सुखाम् या भक्तेषु ददाति सन्तत सुखम् च लक्ष्मीम् तथा सौन्दर्यम् निगमागमार्थकवितां सत्पुत्र सम्पत्सुखाम् या भक्तेषु ददाति सन्तत सुखम् वाणीं च लक्ष्मीं तथा सौन्दर्यम् निगमागमार्थकवितां सत्पुत्र सम्पत्सुखाम् या भक्तेषु ददाति सन्ततसुखम् वाणीं च लक्ष्मीं तथा सौन्दर्यम् निगमागमार्थकवितां सत्पुत्र सम्पत्सुखां या भक्तेषु ददाति सन्तत सुखं वाणीं च लक्ष्मीं तथा सौन्दर्यम् निगमागमार्थकवितां सत्पुत्र सम्पत्सुखां या भक्तेषु ददाति सन्ततसुखं वाणीं च लक्ष्मीं तथा सौन्दर्यम् निगमागमार्थकवितां सत्पुत्र सम्पत्सुखाम् या भक्तेषु ददाति सन्तत सुखम् वाणीं च लक्ष्मीं तथा सौन्दर्यम् निगमागमार्थकवितां सत्पुत्र सम्पत्सुखाम् या भक्तेषु ददाति सन्ततसुखम् वाणीं च लक्ष्मीं तथा सौन्दर्यम् निगमागमार्थकवितां सत्पुत्र सम्पत्सुखाम् या भक्तेषु ददाति सन्तत सुखम् वाणीं च लक्ष्मीम् तथा सौन्दर्यम् निगमागमार्थकविताम् सत्पुत्र सम्पत्सुखाम् या भक्तेषु ददाति सन्ततसुखम् वाणीं च लक्ष्मीम् तथा सौन्दर्यं निगमागमार्थकवितां सत्पुत्र सम्पत्सुखां या भक्तेषु ददाति सन्तत सुखं वाणीं च लक्ष्मीं तथा सौन्दर्यं निगमागमार्थकवितां सत्पुत्र सम्पत्सुखां या भक्तेषु ददाति सन्ततसुखं वाणीं च लक्ष्मीं तथा सौन्दर्यम् निगमागमार्थकवितां सत्पुत्र सम्पत्सुखा या भक्तेषु ददाति सन्तत सुखम् वाणीं च लक्ष्मीं तथा सौन्दर्यम् निगमागमार्थकवितां सत्पुत्र सम्पत्सुखाम् या भक्तेषु ददाति सन्ततसुखम् वाणीं च लक्ष्मीं तथा सौन्दर्यम् निगमागमार्थकविताम् सत्पुत्र सम्पत्सुखाम् या भक्तेषु ददाति सन्तत सुखम् वाणीं च लक्ष्मीम् तथा सौन्दर्यम् निगमागमार्थकविताम् सत्पुत्र सम्पत्सुखाम् या भक्तेषु ददाति सन्ततसुखम् वाणीं च लक्ष्मीम् तथा सौन्दर्यम् निगमागमार्थकवितां सत्पुत्र सम्पत्सुखा या भक्तेषु ददाति सन्तत सुखम् वाणीं च लक्ष्मीं तथा सौन्दर्यम् निगमागमार्थकवितां सत्पुत्र सम्पत्सुखाम् या भक्तेषु ददाति सन्ततसुखम् वाणीं च लक्ष्मीं तथा सौन्दर्यम् निगमागमार्थकवितां सत्पुत्र सम्पत्सुखा या भक्तेषु ददाति सन्तत सुखम् वाणीं च लक्ष्मीं तथा सौन्दर्यम् निगमागमार्थकवितां सत्पुत्र सम्पत्सुखाम् या भक्तेषु ददाति सन्तत सुखम् वाणीं च लक्ष्मीं तथा सौन्दर्यम् निगमागमार्थकविताम् सत्पुत्र सम्पत्सुखाम् या भक्तेषु ददाति सन्ततसुखम् वाणीम् च लक्ष्मीम् तथा सौन्दर्यम् निगमागमार्थकविताम् सत्पुत्र सम्पत्सुखाम्